శ్రీ గురుభ్యో నమః. హరి ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పత ఆనశృण्वन्नोतिभिः सेदसाधनं प्रणो देवी सरस्वती वाचभिर्वाजिनीवते धीनामभित्रयवतो गणेशाय नमः. सरस्वत्यै नमः. श्रीगुरुभ्यो नमः. हरिः ओम्. ॐ सहस्रशीर्षा पुरुषः सहस्राच्च सहस्रपात् स भूमिं विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदं सर्वं यद्भूतं यश्च भव्यं उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः आदोऽस्य विश्वाभूतानि प्रपादस्यामृतं दिवे प्रपादूर्त्वोदयेत् पुरुषः आदोऽस्येहाद्भवात् पुनः ततो विश्वं दक्रामद शासनानशने अभीतस्मात् विराडजायत विराजो अधिपूरुषः सजादो अत्यरिश्चत पश्चात् भूमिमदो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वदः वसन्तो अस्यासीधाज्यं ग्रीष्मयुग्मः शरद्दविः सप्तास्यासन् परितयः त्रिसप्तः समितकृताः देवायत्यज्ञन्तन्वानाः अभग्नन् पुरुषं वशं तं यज्ञं बर्हिषे प्रौक्षन् पुरुषं जातमकृतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्मादिज्ञात् सर्वौदः सम्प्रतं बृहदाध्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यांश्च ये तस्मादिज्ञात् सर्वौदः ऋचः सामानि जग्झुरे छन्दागुंसि जग्झुरे तस्माद् यदस्तस्मानजायत तस्मादश्वा अजायन्त ये केशोभयादितः गावो हजग्झुरे तस्माद् तस्माद्जाता अजावयः यत्पुरुषं व्यदतुः कथिताभ्यकल्पयन् मुखं यमस्य कौ बाहु का ऊरुबाधा उच्चयत् ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यत्वैश्चः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादीन्द्रस्याग्निश्च प्राणाद्वायुरजायत नाभ्याम् आसीदन्तरिक्षं शीष्णौद्यौ समवर्तत अभ्यां भूमिर्दिशस्थोत्रः तथा लोकागुम् अकल्पयन् एनाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विबधनि यदास्थे दादा पुरस्ताद्यमुदा जहार सक्रप्रविद्वान् प्रतिशश्चतस्रजः ममेवं विद्वान्नं मृतैः भवति अन्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनागं महिमानस्य सन्त यत्र पूर्वे साध्या सन्ति देवाः. ॐ नमो नारायणाय. ॐ अभ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततादि तस्य त्वष्टाविदद्रूपमेदि तत्पुरुषस्य विश्वमाजानमग्रेः वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् ममेवं विद्वान्नं मृतैः भवति अन्यः पन्था विद्यतेनाय प्रजापतिश्चर्गर्भेऽन्तः अजायमानो बहुधा विजायते तस्य देहा परिजानन्ति योनिं मरेत्येनां पदमिच्छन्ति भेदसः यो देवेभ्यः दपति
यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मय ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा सन्वसेः हरीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याक्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणां तच्छय्यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीर्स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजम् एण्णो अस्तुद्धिपते तं चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतः परमान् नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषत्तद्विश्वोपजीवते हरिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्म तत्त्वं नारायणः परः नारायणपरोध्यासाधानं नारायणः परः यश्च किञ्चित् जगत्सर्वं दृश्यते श्रूयते विवा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमभ्यहं कविकुं समुद्रेन्तं विश्वशम्भुवं पद्मघोषप्रतीकाशकं हृदयं चाप्यतामहम् अधो निश्चाविदस्थान्तेनाभ्यामुपरितिष्ठते बालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततगुं शिलाभिस्तुलं भक्त्याघोषसन्निभं तस्यान्ते सुशिरगं सहस्रं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्थिर्विश्वतोमुखः सोऽग्रभग्भुवजन् तिष्ठन्नाहारमजरकविः श्रीयगोर्धमदश्याहिरश्मयस्तस्य सन्तता सन्तापयति स्वं देहमापादधनमस्तकः तस्य मध्ये वह्निशिखा अणीयो ओर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे भवाश्वरः नीवारशोकवत्तन्वे भीताभा आस्वत्तणूपमा तस्य आशिखाया मध्ये परमा आत्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोक्षर परमेश्वराढ हृतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् शरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं नित्यस्मरणं परमपावनं सत्यसायिनं गजाननं गुरुशरणं परमपावनं सत्यसायिनं गजाननं गुरुचरणं परमपावनं सत्यसायिनं गजाननं भवभयहरणं
गजाननं हे भवभयहरणं परमपावनं सत्यसायिनं गजाननं भवभयहरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं नित्यस्मरणं परमपावनं सत्यसायिनं गजाननं नित्यस्मरणं परमपावनं सत्यसायिनं गजाननं गुरुशरणं परमपावनं सत्यसायिनं गजाननं गुरुशरणं परमपावनं सत्यसायिनं गजाननं भवभयहरणं परमपावनं सत्यसायिनं गजाननं हे भवभयहरणं परमपावनं सत्यसायिनं गजाननं गणेशशरणं परमपावनं सत्यसायिनं गजाननं प्रणाम सतकोटि प्रणाम कोटि प्रणाम सतकोटि प्रणाम हे दीननाथ साई राम हे दीननाथ साई राम हे दीननाथ साई राम हो भक्तों के तुझे अवतारा नंद के लाल त्रिपुरी के साई गोपाल हे दीननाथ साई राम हे दीननाथ साई राम हे दीननाथ साई राम कोटि प्रणाम कोटि प्रणाम हे दीननाथ साई त्रिपुरी के साई गोपाल हे दीननाथ साई राम हे दीननाथ साई राम हे दीननाथ साई राम शतकोटि प्रणाम सिंहवाहिनी साई नारायणी सिंहवाहिनी साई नारायणी
మహేశ్వరి దుర్గా భవాని సింహవాహిని సాయి నారాయణి అఖిలాండేశ్వరి జయ జగజనని భయప్రదాయిని ఆనందరూపిణి మంగళకారిణి మోక్షప్రదాయిని మంగళకారిణి ముక్తిప్రదాయిని సింహవాహిని సాయి నారాయణి మహేశ్వరి దుర్గా భవాని సింహవాహిని సాయి నారాయణి అఖిలాండేశ్వరి జయ జగజనని అభయప్రదాయిని ఆనందరూపిణి మంగళకారిణి మోక్షప్రదాయిని మంగళకారిణి ముక్తిప్రదాయిని సింహవాహిని సాయి నారాయణి హర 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 మహాదేవ శివ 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 సదా శివ హర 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 మహాదేవ శివ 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 సదా శివ ఓం హర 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 మహాదేవ హరి ఓం నమో నమో నమః శివాయ హరి ఓం నమో నమో నమః శివాయ బ్రహ్మా విష్ణు సురార్చితాయ ఓం నమో నమో నమః శివాయ ఉమా గణేశ శరవణ సేవి ఓం నమో నమో నమః శివాయ హరి ఓం నమో నమో నమః శివాయ హరి ఓం నమో నమో నమః శివాయ హర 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 మహాదేవ శివ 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 సదా శివ ఓం హర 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 మహాదేవ హరి ఓం నమో నమో నమః శివాయ బ్రహ్మా విష్ణు సురార్చితాయ ఓం నమో నమో నమః శివాయ ఉమా గణేశ శరవణ సేవి ఓం నమో నమో నమః శివాయ హరి ఓం నమో నమో నమః శివాయ హరి ఓం నమో నమో
రామ జయ రామ జయ జయ రామ శ్రీరామ జయ రామ జయ జయ రామ శ్రీరామ జయ రామ సుందర నామ శ్రీరామ జయ రామ జయ జయ రామ శ్రీరామ జయ రామ మంగళ రామ శ్రీరామ జయ రామ ఆత్మా రామ శ్రీరామ జయ రామ సీతారామ శ్రీరామ జయ రామ సాయి రామ శ్రీరామ జయ రామ సత్య సాయి రామ శ్రీరామ జయ రామ జయ జయ రామ శ్రీరామ జయ రామ సుందర నామ శ్రీరామ జయ రామ జయ జయ రామ శ్రీరామ జయ రామ మంగళ రామ శ్రీరామ జయ రామ ఆత్మా రామ ఆత్మా రామ ఆత్మా రామ శ్రీరామ జయ రామ ఆత్మా రామ శ్రీరామ జయ రామ సీతారామ శ్రీరామ జయ రామ సాయి రామ శ్రీరామ జయ రామ సత్య సాయి రామ శ్రీరామ జయ రామ జయ జయ రామ కవిలోలానందలాల కవిలోలానందలాల बाबा आओ मेरे कीर्तन में
ज्योति जगा दो साई, ज्योति जगा दो साई, जीवन ज्योति तुम हो पाए, ज्योति तुम हो पाए, जीवन ज्योति तुम हो पाए, बाबा आओ मेरे कीर्तन में, अंतर्यामी दर्द दिखाओ, भैया हमारी पार लगाओ, हमारी पार लगाओ, आओ मेरे कीर्तन में, अंतर ज्योति जगा दो साई, जगा दो साई, जगा दो साई, अंतर ज्योति जगा दो साई, जीवन ज्योति तुम हो साई, जीवन ज्योति तुम हो साई, बाबा आओ मेरे कीर्तन में, दीनबंधु विठ्ठला जय, करुणा सिंधु विठ्ठला जय, हे दीनबंधु विठ्ठला जय, करुणा सिंधु विठ्ठला जय, विठ्ठला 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 जय, विठ्ठला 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 जय, पंढरीनाथा विठ्ठला जय, पांडुरंगा विठ्ठला जय, भक्तिपुरीशा विठ्ठला जय, शांती निलया विठ्ठला जय, विठ्ठला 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 जय,
लोका सुखिनो लोका सुखिनो भवन्तु लोका सुखिनो भवन्तु शांति शांति जय बोलो भगवान श्री सत्य साई बाबा जी की।